ब्रह्मणे धीमहि तन्नो गुरुः प्रचोदयात् आकाशकान्तोऽयं यदच्चिकति सागरं सर्वदेवा नमस्कारां देशमं प्रतिगच्छति तदङ्ग आत्मनमस्कारां मन्त्रप्रदक्षिणे नमः ओं ज्ञानगानजपापञ्जन्मा तत्तानो नमः सुवर्ण दिव्य मन्त्रपुष्पं समर्पयामि नादबिन्दु कलात्मकं दलनादभेद विनोदकं मन्त्रराज विराजितं निजमण्डलान्तर्वासितं पञ्चवर्णमखण्डमद्रुतमादिकारणमच्युतातिरूपकं ब्रह्मतत्त्वविनिश्चयं निरतानुमोक्षसुबोधकं प्रातरेव हि मानसान्तर्भावये गुरुपादुकां भावये गुरुपादुकां बुद्धिरूपमकेलनं निजशुद्धसंयमिगोचरं प्रातरेव हि मानसान्तर्भावये गुरुपादुकां भावये गुरुपादुकां हृद्भुतं विमलं मनोज्ञविभासितं परमाणुकं नीलमध्यसुनीलसन्निभमादिबिन्दुविद्युदादिविभासितं रातरेव हि मानां भावये गुरुपादुकां पञ्चकोशगुणत्रयामि भावये गुरुपादुकां भावये गुरुपादुकां पञ्चमोत्रसुलभ्यदर्शन पावमात्रमिदुर्मणदर्शिकासममायकं प्रातरेव हि मानसान्तर्भावये गुरुपादुकां भावये